अथ 16अधिकशततमः सर्गः। प्रतियाते तु भरते वसन् रामस्तदा वने लक्षयामास सोद्वेगमथौत्सुक्यम् तपस्विनाम् ये तत्र चित्रकूटस्य पुरस्तात्तापसाश्रमे राममाश्रित्य निरतास्तानलक्षयदुत्सुकान् नयनैर्भ्रुकुटीभिश्च रामम् निर्दिश्य शङ्किताः अन्योन्यमुपजल्पन्तः शनैश्चक्रुर्मिथः कथाः तेषामौत्सुक्यमालक्ष्य रामस्त्वात्मनि शङ्कितः कृताञ्जलिरुवाचेदमृषिम् कुलपतिम् ततः न कश्चिद्भगवन् किञ्चित् पूर्ववृत्तमिदम् मयि दृश्यते विकृतम् येन विक्रियन्ते तपस्विनः प्रमादाच्चरितम् किञ्चित् कच्चिन्नावरजस्य मे लक्ष्मणस्य ऋषिभिर्दृष्टम् नानुरूपम् महात्मनः कच्चिच्छुश्रूषमाणावः शुश्रूषणपरामयी प्रमदाभ्युचिताम् वृत्तिम् सीतायुक्तान्न वर्तते अथ ऋषिर्जरया वृद्धस्तपसा च जराङ्गतः वेपमान इवोवाच रामम् भूतदयापरम् कुतः कल्याणसत्त्वायाः कल्याणाभिरतेः सदा चलनन्तात वैदेह्यास्तपस्विषु विशेषतः त्वन्निमित्तमिदम् तावत्तापसान् प्रतिवर्तते रक्षोभ्यस्तेन संविघ्नाः कथयन्ति मिथः कथाः रावणावरजः कश्चित् खरो नामेह राक्षसः उत्पाट्यतापसान् सर्वान् जनस्थाननिवासिनः धृष्टश्च जितकाशी च नृशंसः पुरुषादकः अवलिप्तश्च पापश्च त्वाम् च तात न मृष्यते त्वम् यदा प्रभृतिः ह्यस्मिन्नाश्रमे तात वर्तसे तदा प्रभृतिरक्षांसि विप्रकुर्वन्ति तापसान् दर्शयन्ति हि बीभत्सैः क्रूरैर्भीषणकैरपि नानारूपैर्विरूपैश्च रूपैरसुखदर्शनैः अप्रशस्तैरशुचिभिः सम्प्रयुज्य च तापसान् प्रतिघ्नन्त्यपरान् क्षिप्रमनार्याः पुरतस्थितान् तेषु तेष्वाश्रमस्थानेष्वबुद्धमवलीय च रमन्ते तापसांस्तत्र नाशयन्तोऽल्पचेतसः अवक्षिपन्ति सृग्भाण्डानग्नीन् सिञ्चन्ति वारिणा कलशांश्च प्रमर्दन्ति हवने समुपस्थिते तैर्दुरात्मभिराविष्टानाश्रमान् प्रजिहासवः गमनायान्यदेशस्य चोदयन्त्यषयोद्यमाम् तत्पुरा रामशारीरीमुपहिंसाम् तपस्विषु दर्शयन्ति हि दुष्टास्ते त्यक्ष्याम इममाश्रमम् बहुमूलफलम् चित्रमविदूरादितो वनम् अश्वस्याश्रममेवाहम् श्रयिष्ये सगणः पुनः खरस्त्वय्यपि चायुक्तम् पुरा राम प्रवर्तते सहास्माभिरितो गच्छ यदि बुद्धिः प्रवर्तते सकलत्रस्य सन्देहो नित्यम् युक्तस्य राघव समर्थस्यापि हि सतो वासो दुःखमिहाद्यते इत्युक्तवन्तम् रामस्तम् राजपुत्रस्तपस्विनम् न शशाकोत्तरैर्वाक्यैरवबद्धुम् समुत्सुकम् अभिनन्द्य समापृच्छ्य समाधाय च राघवम् स जगामाश्रमम् त्यक्त्वा कुलैः कुलपतिः सह रामः संसाध्य ऋषिगणमनुगमनात् देशात् तस्मात् कुलपतिमभिवाद्य ऋषिम् सम्यक् प्रीतैस्तैरनुमत उपदिष्टार्थः पुण्यम् वासाय स्वनिलयमुपसम्पेदे आश्रममृषिविरहितम् प्रभुक्षणमपि न जहौ स राघवः राघवम् हि सततमनुगतास्तापसाश्चार्षचरिते धृतगुणाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 16अधिकशततमः सर्गः।